राष्ट्रभुता राष्ट्रमो सजाता सजाता राष्ट्रमो राष्ट्रभुता प्रभुता राष्ट्रमो सजाता राष्ट्रभुतलिति राष्ट्रभृतः राष्ट्रमो सजाता सजाता राष्ट्रमो राष्ट्रमो सजाता राष्ट्रेण राष्ट्रेण सजाता राष्ट्रमो राष्ट्रमो सजाता राष्ट्रेण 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 सजाता सजाता राष्ट्रेणैवैव राष्ट्रेण सजाता सजाता राष्ट्रेणैव सजाता इति सा जाता राष्ट्रेणैवैव राष्ट्रेण राष्ट्रेणैव अस्मा एव राष्ट्रेण राष्ट्रेणैवास्मै एवास्मा अस्मा एवैवास्मै राष्ट्रमो राष्ट्रमस्मा एवैवास्मै अस्मै राष्ट्रगो राष्ट्रमस्मा अस्मै राष्ट्रगो सजातान् सजातान् राष्ट्रमस्मा अस्मै राष्ट्रगो सजातान् राष्ट्रमो सजातान् सजातान् राष्ट्रमो राष्ट्रमो सजातान् वाव सजातान् राष्ट्रमो राष्ट्रमो सजातान् सजातान् वाव सजातान् सजातान् वरुन्धे रन्धेव सजातान् सजातान् वरुन्धे सजातानिति सा जातान् अवरुन्धे रन्धे वावरुन्धे ग्रामे ग्रामे रन्धे वावरुन्धे ग्रामे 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 रन्धे रन्धे ग्राम्येवैव ग्रामे रन्धे रन्धे ग्राम्येव ग्राम्येवैव ग्रामे ग्राम्येव भवति भवत्येव ग्रामे ग्राम्येव भवति एव भवति भवत्येवैव भवति भवतीति भवति यच्छिध्यते विशो यथा प्रदेव वर्णौ रता यदेव सत्यविद्यवे यद्यञ्चेदं वरुणते व्यजने भद्रोऽहं मनश्यामि